ओ ठीक वक्रतुंड महाकाय सूर्य कोटि सम प्रभा निर्विघ्नं कुरु मे देव सर्व कार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। नमस्कार गुरु जी। नमस्कार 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 टू एवरीबॉडी। गुरु जी दोस्त विजय जी एंड रवि जी आर रेडी। शैल आई टेल देम टू चैंट? या प्लीज सर। गुरु जी विल गो एज पर लाइक द लास्ट क्लास। दे विल चैंट फर्स्ट देयर चॉइस एंड यू कैन आस्क देम टू। या प्लीज। ओके थैंक यू। रवि जी यू कैन स्टार्ट। गुरु जी आई एम chanting 18th chapter 61 to 66. Yeah. Shri Bhagavan Uvacha Ishvara Sarva Bhutanam Hridye Sherjuna Tishtati Brahmayan Sarva Bhutani Yantra Rudhani Mayaya Tameva Sharanam Gacha Sarva Bhavena Bharata Tatpasa तत्प्रसादात् परं शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया विमृश्यैतदशेषेण यतेच्छसि तथा कुरु। सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति तथो वक्ष्यामि ते हितं मन्मना भव मद्भक्तः मध्याजी मां नमस्कुरु। मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। प्लीज चैंट The 15th chapter. Yes. 41 to. Sorry. Not 15th. 17th chapter. 17th chapter. 21 to 26. 21 to 26. श्री भगवान उवाच यत्तु प्रत्युकारार्थं फलमुद्यशिवा पुनः दीयते च परिक्लिष्टं तद्धानं राजसं स्मृतं अदेशकाले यद्धानं अप्राप्तेभ्यश्च दीयते असकृद्धमवज्ञातं तत्तामसमुदाहृतम्। ओं तत्स ओं सत्सदिति निर्देशः ब्रह्मणस्त्रिविध स्मृतः ब्रह्मणस्थेन वेदाश्च यज्ञाश्च विहिता पुरा ब्राह्मणस्थेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मादो मिच्छुताहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां। तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः। सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते
प्रशस्ते कर्मणि तथा सच्छब्द पार्थयुज्यते. Very nice, nicely chanted. Thank you. Next, Vijay ji. Namaste. Hari Om Guruji. Hari Om. I'm chanting, planning to chant chapter 15, 1 to 6. Okay. Om Shri Paramatmane Namaha. अथ पञ्चदशोऽध्यायः श्रीभगवानुवाच ऊर्ध्वमूलमदशाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अदश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अदश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादीर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्घैः गच्छन्त्यमूढाः पदमव्ययं ततः न तदद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. गुरुजी, या यू कैन, या द स्क्रीन वाज लिटिल फ्रोजन, यू नो, इट्स ओके. सो 16th चैप्टर. प्रवृत्तिं च निवृत्तिं च जनान् विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यं प्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिं वष्टभ्य नष्टात्मानोलबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहाद्गृहीत्वा ग्राह्यान् प्रवृत्तन्ते शुचित् प्रताः चिन्तां परिमयां च प्रलयान्तामुपाश्रिताः कामो प्रभोगपरमः एतावदिति निश्चिताः. So little more abhyasa. Yes, sir. Very nice, nicely done. Okay, so continue with your class. Yeah, thank you, Guruji. Thank you. Dhanyavaad, Guruji. Dhanyavaad. Namaskar. What happened, Vijayji? Or complete tune, Master Enga? Totally. You had some tune of your own, but the first portion you really chanted well.
But the next, that means you are really by-hearted and kept ready for the test. Second, so many mistakes. It's okay. Second, yeah, it needs practice. Otherwise, suddenly it won't come. But that thing, how you got it so correct? First 15th chapter, you got it so correct. But tune, I don't know. But whatever tune you said, it came out well. But not the tune that I have taught. Okay, today what we'll do? We'll start from chapter 1. We will read the Dhyana Slokam also. I shall read the Dhyana Slokam and we will start with the... Wait a minute. Just a minute. Yes. Om Pathaya Pratibodhitam Bhagavata Narayanena Swayam Vyasena Gratitam Purana Munina Madhye Mahabharatam Advaitamrita Varshini Bhagavati Ashtadashadhyayini Ambatvamanusandadhami Bhagavat गीते भवद्वेषिणी नमोस्तुते व्यास विशाल बुद्धे फुल्लारविन्दाय तपत्र नेत्र येन त्वया भारत तैल पूर्णः प्रज्वालितो ज्ञानमय प्रदीपः प्रपन्न पारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् भीष्मद्रोणतटाजयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकेशवः पाराशर्यवच सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानकेसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जन षट्पदैरहरः पेपीयमानं मुदा भूयाद्भारत पङ्कजं कलिमल प्रध्वंसि न श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितगतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुःसुरासुरगणाः देवाय तस्मै नमः. Now I'll start with Ravi ji. Each one of you will chant 4 shlokas, chapter 1. Okay? Okay. Om Shri Paramatmane Namaha Atha Prathamodhyayah धृतराष्ट्रोवाच धर्मक्षेत्रे कुरुक्षेत्रे तमवेतायुयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानेकं व्यूढं दुर्योधनस्तदा
आचार्य मुपसंगम्य राजा वचनम अब्रवीत पश्यैतां पांडुपुत्राणां आचार्यां महतीं च मूम् आचार्य महतीं च मूम् पश्यैतां पांडुपुत्राणां आचार्य महतीं च मूम् व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः. नेक्स्ट वेंकटरामन्जी. दृष्टके दुश्चैकितानः काशीराजश्च वीर्यवान् पुरजित गुंदि भोजश्च शैव्यश्च नरपुंगवः युधा मन्युश्च विक्रांतः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव मखारथाः अस्माकं तु विष्टाये तान्निबोधत् विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समिधञ्जयः अश्वत्थामाविकर्णश्च सौमदत्तिस्तथैव च. नेक्स्ट सुधाजी. अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विधर्मे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धपितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान्. Udaji, I just wanted to tell you that day you didn't take up this Shruti. You saw you during the test, you took so much low. Maybe you are so much afraid or not, it couldn't come out so. Now it is so loud and so beautifully it is coming. But you really chanted correctly, but you could have, this voice I was expecting didn't come that day. I didn't throw my voice. I know, now it is so low. Very low. So beautifully. I mean, you took a lower Shruti, and but you really chanted well. It's okay, all the best. Now next, Vijayji. तत शंकश्च वीर्यश्च पणवानक गोमुखाः 113 नो ओ यस ओके सॉरी सॉरी तत शंकश्च वीर्यश्च पणवानक गोमुखाः सहसैवाभ्य हन्यन्त सशब्दस्तु मुलोक मुलोभवत् ततश्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्कौ प्रदद्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ. काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च शात्यकिश्चापराजितः
द्रुपदो द्रौपदेयाश्च सर्वस पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान्दद्मुक् पृथक् पृथक् सघोषोदात्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अतस्व्यवस्थितान् दृष्ट्वा दातराष्ट्रान् कपिध्वजः प्रवृते शस्त्रसम्पाते ननुरुद्दम्य पाण्डवः. नेक्स्ट् वनमालाजि. ऋषिकेशं तदा वाक्यं युदा इदमागमहीपते अर्जुन उवाच तेनयोर्वयोर्मध्ये रथं स्थापय मेच्युत यावदेतान्निरीक्षेहं यो द्युकामानस्वस्थितान् कैर्मया सह यो द्रव्य कैर्मया सह यो द्रव्यम् अस्मिन् जनासमुद्यमे योच्यमानानवेक्षेहं एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः. सञ्चय उवाच एवमुक्तो हृषिकेशो कुडाकेशेन भारत तेन योरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्. नेक्स्ट् श्रीविद्याजी. श्रीविद्याजी 25 लाइन पढ़ीमा. உங்களோட ஆடியோவே வரல. வரலையா? ஓகே, தென் ஐ வில் கோ டு பவானிஜி. ஓகே பவானிஜி, யூ கேன் ரீட். பீஷ்மத்ரோண பிரமுகுதஹ சர்வேஷாம் ச மஹீக்ஷிதாம் உவாச்ச பார்த்த பஷ்யைதான் சமத் वेतान् कुरोनिति तत्रा पश्यत् स्थितान् पार्थः पितृनाथा पितृनाथ पितामहान् आचार्यान् मातुलान् भ्रातान् भ्रातॄन् पुत्रान् पौत्रान् सुहृदैश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् वस्थितान् कृपया परया विष्टः विशीद त्रिदमब्रवीत् विशीदन्निदमब्रवीत् अर्जुन उवाच दृष्टद्रोमं दृष्ट्वेमं दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितम् युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि. सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गांडीवं स्रंसते हस्तात् त्वक्त्वैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः
निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो नुपश्यामि हत्वा स्वजन माहवे न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च हिम्नो राज्येन गोविन्द किं भोग किं भोगैर्जीवितेन वा। नेक्स्ट रविजी। येषामर्थे कांक्षितं नः राज्यं भोगः सुखानि च तयिमेव स्थिता युद्धे प्राणांस्त्यक्त्वा धनानि च आचार्या पितरः पुत्राः तथैव च पितामहाः मातुला श्वशुरा पौत्राः शाला सम्बन्धिनस्तथा एतान् न हन्तुमिच्छामि गणतोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतो किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिस्यार्जनार्धन पापमेवाश्रयेदस्मान् हत्वैतान्नाततायिनः। नेक्स्ट वेंकटरामन्जि। तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् सभान्तवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येदेन पश्यन्ति लोभो हतश्चेदसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापा तस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृष्णं अधर्मोऽभिभवत्युध। सुधाजी। अधर्माभिभवा कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु वाष्णेय जायते वर्णसंकरः संकरो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानां वर्णसंकरकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्थन नरके नियतं वासः भवतीत्यनु शुश्रुमा। नेक्स्ट विजयजी। अहो बत महत् पापं कर्तुं व्यवस्थितो वयम् व्यवसिता वयम् यद्राज्य सुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतिकारं अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमत्तरं भवेत्। संजयोवाच एवमुक्त्वा अर्जुनः संके रथोपस्त उपविशतः विसृज्य सशरं चापं शोकसंविग्न मानसः। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमो अध्यायः। मामी नेक्स्ट। ओम परमात्मने नमः। द्वितीयो अध्यायः। संजय उवाच तम तथा कृपया विष्टं
अश्रुपूर्णाकुले क्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वा कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन चैभ्यं मास्मगमपार्थ नैत नैतत्त्वयुपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्त्वोत्तिष्ठपरन्तप अर्जुन उवाच कथं भीष्ममिदं सङ्ख्ये कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन नेक्स्ट वनमालाजी गुरोणहत्वाधि महानुभावान् श्रेयो भोक्तुं वक्ष्यमपि इपीह लोके हत्वार्थकामां गुरुनिहैव गुरुनिहैव कुञ्जीय बोधान् रुधिर प्रतिग्धान् न चैत कतरन्नो गरीयो यद्भागयेम यदि वा न जयेयुः यानेव हत्वान जिजीविषामः देवस्थिता प्रमुखे धार्तराष्ट्रः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्म सम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेहं शाधि मां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्चो ओके ओके रीड इट वन मोर या लास्ट नहि प्रपश्यामि ममापनुद्यात् यच्चोकमुच्चोषण इन्द्रियाणाम् अवाप्य भूमौ वसपत्नवृद्धं राज्यं सुराणाम् अपि चाधिपत्यम् ऐ एम रीडिंग इट फ्रॉम सेल आई नो व्हाई यू आउटसाइड व्हाट हैपेंड टू योर बुक आई एम आउटसाइड मद्रास चेन्नई आई एम ओके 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 गो अहेड ओके आई डिडंट ब्रिंग माय बुक दैट्स ओके भवानी जी नेक्स्ट संजय उवाच एवमुक्त्वा हृषीकेशं गुडाकेश परन्तप न योत्स्य इति गोविन्द न योत्स्य इति गोविन्द मुक्त्वा तूष्णीं न योत्सीति गोविन्दं उक्त्वा तूष्णीं बभूवः अप्रि नयोत्स इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशः प्रसहिन्नव भारत प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः श्रीभगवानुवाच अशोच्यान् अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश भाषसे गतासून गतासूंश्व नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जानादिपाः
नच्चैव न भविष्यामः सर्वे वयम् अतः परम्। नेक्स्ट अय्यर जी kindly unmute अय्यर जी का अनम्यूट यस नोस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहांतर प्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्श्यास्तु कौन्तेया शीतोष्ण सुख दुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत यं हि न व्यतयन्त्येते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावः ना भावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः त्वनयोस्तत्त्वदर्शिभिः। नेक्स्ट विद्याजी आर यू कैन यू रीड नाउ अनम्यूट योरसेल्फ या चैप्टर 2 श्लोका नंबर 17 यू आर नॉट ऑडिबल ओके ओके रवि जी कंटिन्यू नो ही डिडंट रिलीज द म्यूट नो बट इवन आफ्टर दैट शी रिलीज्ड म्यूट इवन आफ्टर दैट शी वाज नॉट कुड नॉट बी हर्ड ओके देन रवि जी ओके अविनाशी तु तद्विद्धि अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हसि अन्तवन्त इमे देहाः नित्यस्योका शरीरिणः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्मात् युद्धस्व भारत ययेनं वेत्ति हन्तारं यच्छैनं मन्यते हतम् उभौ तो न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्य शाश्वतोऽयं पुराणः न हन्ते न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यं येनमजमव्ययं कथं च पुरुषपार्थ कं घातयति हन्तिकं वासांसि जीर्णानि यदा विहाय नवानि कृष्णादिनरो पराणि गृह्णाति गृह्णाति नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि सह्यादि नवानि देहि अन्यानि सम्याति अन्यानि सह्यादि नवानि देहि नयनं चिन्तन्ति शस्त्राणि नयनं दगति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अछेद्योऽयं महात्योऽयम् अक्लेद्यो योष एव च नित्य सर्वगत अछेद्यो महात्योऽयम् अक्लेद्यो शोष एव च नित्य सर्वगतस्ताणुः अचलोऽयं सनातनः। अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येद्धे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधव्नान्येव तत्र का परिदेवना।
आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैनमन्य शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवद्योयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य என்னோட இன்டர்நெட் போயிடுதா சோபபன்னம் ஸ்வர்கத்வாரமபாவ்ருதம் சுகி நக்ஷத்ரியா பார்த்த லபந்தே யுத்தம் யுத்தமீத்ருஷம் நெக்ஸ்ட் மாமி अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्म कीर्ति च कीर्तिं च अधर्मं धर्मं कीर्तिं इमे रेंडु कुंडलियो ततः स्वधर्मं कीर्तिं च हित्वा पापम अवाप्स्यसि अकीर्ति चापि भूतानि कथयिष्यन्ति ते व्यया संभावितस्य च कीर्तिर् कीर्तिः संभावितस्य च कीर्तिः मरणादि नित्यते भयाद्रणादुपरतं मंस्यन्ते त्वामकारतागा येषां च त्वं बहुमतो बहुमतः भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं न किम् निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् अतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि येषा ते हिता साङ्ख्ये बुद्धियोगे किमां शृणु बुद्धया भुक्तो यया पार्थ सर्वबन्धं प्रहास्यति बुद्ध्या युक्तो यया पार्थ बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यति नेहाभिक्रमणा स्वस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् எக்ஸ்கியூஸ் மீ ஸ்ரீவித்யாவ ஃபுல்லா ஆஃப் பண்ணிட்டு திருப்பி ஆன் பண்ண சொல்லுங்க என்னோடதுல அன்னைக்கு அப்படியாச்சும் வந்துருச்சு व्यवसायात्मिका बुद्धिः एकेह कुरुनन्दना बहुशाखा ह्यनान्तश्च ह्यान्ताश्च बुद्धयो व्यय साईनां यामि मां पुष्पितां वाचं प्रवर्तन्त्य विपश्चिताः नान्यादस्तीति वादिनः कामात्
मानः स्वर्गपरा जन्म कर्म फल प्रदाम क्रिया विशेष बहुलाम भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां तया पहृत चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते नेक्स्ट अय्यर जी त्रैगुण्य विषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्तः निर्योगक्षेम आत्मवान् यावानर्त उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मण्यस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फलहेतुर्भूः मा ते सङ्गोस्त्वकर्मणि योगस्थकुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जया सिद्ध्यसिद्ध्योस्समो भूत्वा समत्वं योग उच्यते श्री विद्याजी कूरेण क्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ताति फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ताः यदा ते मोहकलिलं बुद्धिर्व्यतिकरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च प्रति विप्रतिपन्नाते यदा स्थास्यसि निश्चला समाधावचला बुद्धिः तथा योगमवाप्स्यसि अर्जुन उवाच चतप्रज्ञस्य का भाषा समाधिस्थस्य केशव चितदी किं प्रभाषेत किमासीत् व्रजेत किं श्रीभगवान् उवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः चितप्रज्ञस्ततोच्यते दुःखेष्वनु दिग्विघ्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः चितधीर्मुनिरुच्यते सर्वत्र नभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तत्र प्रज्ञा प्रतिष्ठिता यथा संहरते चायं कूर्मोङ्खानीव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तच्च प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाधीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः
संगस्तेषूपजायते संगात् संजायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृति विभ्रमः स्मृति भ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति राग द्वेष वियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति नेक्स्ट विजयजी प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो याशु बुद्धिपर्यवतिष्ठते नासति नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जाग्रति भूतानि शानि सा पश्यतो मुनेगे आपूर्यमाणमचल प्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे सशान्तिमाप्नोति न कामकामी विगाय कामान्यः सर्वान् पुमां चरति निःस्पृगः निर्ममो निरहङ्कारः सशान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य मुह्यति स्थित्वा श्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सते इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः So we will, I'll say the concluding prayers. So next class also we will do Bhagavad Gita only. Okay. Yes. Om Purnamada Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate Om हरि श्री गुरुभ्यो नमः हरि सर्वेभ्यः धन्यवादः नमस्ते भगिनी राम राम भगिनी धन्यवादः प्लीज डू रीड कीप रीडिंग सो दैट यू